आदौ संस्कृतभारती जनेभ्यः अस्य लघुचलनचित्रोत्सवस्य आयोजनार्थं बहवः धन्यवादं समर्पयामि। इंटरनेशनल संस्कृत शार्ट फिल्म फेस्टिवल 2026 मध्ये अस्मात् लघुचलनचित्रम् अस्तेयम् इत्यस्मै प्राप्तपुरस्कारेण गौरवम् अनुभवामि। अस्तेयम् इति न केवलं लघ्विकथा अपि तु मनुजेषु मनसः परिवर्तनं समाजस्य च संस्कृतम् एका भाषा मात्रम् इत्येव सर्वैः मन्यते, परं सा केवलं भाषा नास्ति, परम् अस्माकं संस्कारः, तस्य स्मरणमेव अस्तेयम्। अस्य अवसरार्थं सर्वेभ्यः परीक्षकेभ्यः, आयोजकेभ्यः उत एकदन्तगणेभ्यः च धन्यवादं व्याहरामि। ईदृशानां स्थानानां संस्कृतचलनचित्र उद्योगाय आवश्यकता प्रयत्नोऽयं सदा वर्धेत इति आशा। नमो नमः। జై శ్రీమన్నారాయణ. ఇవాళ చాలా సంతోషంగా ఉంది, ఎందుకంటే ఉజ్జయినికి వచ్చాము. సంస్కృత సినిమా హస్తేయంలో నటించిన నటీనటులకు అందరికీ కూడా మనస్ఫూర్తిగా ధన్యవాదాలు చెప్పుకుంటూ మా యొక్క ముఖ్యంగా డైరెక్టర్ గారికి కూడా అభినందనలు తెలియజేస్తున్నాను.